दिन हो या रात, ये 5 देवों की प्रार्थना मंत्र सुनने से आपकी गरीबी का नाश होने के साथ साथ पैसा और 5 लाभ आप तुरंत पाएंगे। भक्तों, जब जीवन की सारी रुकावटें और गरीबी का बोझ हमारे जीवन की तरक्की पर छाया रहता है, जब सारी मेहनत और दैनिक सुख पाने का रास्ता पूरी तरह से बंद हो जाता है, तो उस समय हमारे लिए कोई साधारण उपाय काम नहीं करते। इन सब परेशानियों से मुक्ति के लिए आज हम उन 5 देवताओं से तत्काल फल दिलाने वाली सबसे शक्तिशाली प्रार्थना मंत्र का पाठ करेंगे, जिस पाठ को आप श्रवण कर जीवन में तुरंत सफलता का वरदान प्राप्त करेंगे। भक्तों, इस मंत्र के प्रभाव से 5 ऐसे महत्वपूर्ण लाभ प्राप्त होते हैं जो जीवन की संपूर्णता के लिए जरूरी हैं। स्वास्थ्य, सौभाग्य, यश, तेज और मन की शांति। यदि आप भी इस मंत्र उच्चारण पाठ को श्रवण करते हैं तो आपके भाग्य में भी धन सफलता प्राप्त होने का मार्ग प्रशस्त होने के साथ साथ धन, दौलत, पैसा और ये 5 लाभ पंचदेव तुरंत प्रदान करेंगे। भक्तों, क्योंकि 5 देवों की शक्ति तत्काल फल देने वाली है। जब आप इस मंत्र को सुनते हैं तो आप उनकी शक्ति को इस तरह जगाते हैं कि आपकी किस्मत में दैनिक सुख और लाभ हमेशा के लिए आने लगते हैं। अगर आप अपने जीवन को हमेशा के लिए यश, कीर्ति और अविरत बल से परिपूर्ण रखना चाहते हैं तो आप अपना कर्म सही रखें और आज से शुरू करते हुए नियम के अनुसार दिन हो या रात, जब भी आपको समय मिले इस मंत्र पाठ को संख्या के अनुसार पूरा 108 बार सुने। ओम ऐं ह्रीं क्लीं श्रीं पंचदेवाय सदः फलप्रदायकाय महाशक्तये लंबोदर त्रिनयन गरुत्मत कमलासन तपन देवाय च सर्वदुःखं दारिद्र्यं च दूरय नित्यं धनराशिं स्वास्थ्यं सौभाग्यं यशः तेजः शान्तिं च ददतु गृहे नित्यभोगं नित्यलाभं विस्तारय मम पंचलाभं सदः सिद्धिं च मयि कुरुतां स्वाहा। ओम ऐं ह्रीं क्लीं श्रीं पंचदेवाय सदः फलप्रदायकाय महाशक्तये लंबोदर त्रिनयन गरुत्मत कमलासन तपन देवाय च सर्वदुःखं दारिद्र्यं च दूरय नित्यं धनराशिं स्वास्थ्यं सौभाग्यं यशः तेजः शान्तिं च ददतु गृहे नित्यभोगं नित्यलाभं विस्तारय मम पंचलाभं सदः सिद्धिं च मयि कुरुतां स्वाहा। ओम ऐं ह्रीं क्लीं श्रीं पंचदेवाय सदः फलप्रदायकाय महाशक्तये लंबोदर त्रिनयन गरुत्मत कमलासन तपन देवाय च सर्वदुःखं दारिद्र्यं च दूरय नित्यं धनराशिं स्वास्थ्यं सौभाग्यं यशः तेजः शान्तिं च ददतु गृहे नित्यभोगं नित्यलाभं विस्तारय मम पंचलाभं सदः सिद्धिं च मयि कुरुतां स्वाहा। ओम ऐं ह्रीं क्लीं श्रीं पंचदेवाय सदः फलप्रदायकाय महाशक्तये लंबोदर त्रिनयन गरुत्मत कमलासन तपन देवाय च सर्वदुःखं दारिद्र्यं च दूरय नित्यं धनराशिं स्वास्थ्यं सौभाग्यं यशः तेजः शान्तिं च ददतु गृहे नित्यभोगं नित्यलाभं विस्तारय मम पंचलाभं सदः सिद्धिं च मयि कुरुतां स्वाहा। ओम ऐं ह्रीं क्लीं श्रीं पंचदेवाय सदः फलप्रदायकाय महाशक्तये लंबोदर त्रिनयन गरुत्मत कमलासन तपन देवाय च सर्वदुःखं दारिद्र्यं च दूरय नित्यं धनराशिं स्वास्थ्यं सौभाग्यं यशः तेजः शान्तिं च ददतु गृहे नित्यभोगं नित्यलाभं विस्तारय मम पंचलाभं सदः सिद्धिं च मयि कुरुतां स्वाहा। ओम ऐं ह्रीं
क्लीं श्रीं पञ्चदेवाय सदः फलप्रदायकाय महाशक्तये लम्बोदर त्रिनयन गरुत्मत कमलासन तपन देवाय च सर्वदुःखं दारिद्र्यं च दूरय नित्यं धनराशिं स्वास्थ्यं सौभाग्यं यशः तेजः शान्तिं च ददतु गृहे नित्यभोगं नित्यलाभं विस्तारय मम पञ्चलाभं सदा सिद्धिं च मयि कुरुतां स्वाहा। ॐ ऐं ह्रीं क्लीं श्रीं पञ्चदेवाय सदः फलप्रदायकाय महाशक्तये लम्बोदर त्रिनयन गरुत्मत कमलासन तपन देवाय च सर्वदुःखं दारिद्र्यं च दूरय नित्यं धनराशिं स्वास्थ्यं सौभाग्यं यशः तेजः शान्तिं च ददतु गृहे नित्यभोगं नित्यलाभं विस्तारय मम पञ्चलाभं सदा सिद्धिं च मयि कुरुतां स्वाहा। ॐ ऐं ह्रीं क्लीं श्रीं पञ्चदेवाय सदः फलप्रदायकाय महाशक्तये लम्बोदर त्रिनयन गरुत्मत कमलासन तपन देवाय च सर्वदुःखं दारिद्र्यं च दूरय नित्यं धनराशिं स्वास्थ्यं सौभाग्यं यशः तेजः शान्तिं च ददतु गृहे नित्यभोगं नित्यलाभं विस्तारय मम पञ्चलाभं सदा सिद्धिं च मयि कुरुतां स्वाहा। ॐ ऐं ह्रीं क्लीं श्रीं पञ्चदेवाय सदः फलप्रदायकाय महाशक्तये लम्बोदर त्रिनयन गरुत्मत कमलासन तपन देवाय च सर्वदुःखं दारिद्र्यं च दूरय नित्यं धनराशिं स्वास्थ्यं सौभाग्यं यशः तेजः शान्तिं च ददतु गृहे नित्यभोगं नित्यलाभं विस्तारय मम पञ्चलाभं सदा सिद्धिं च मयि कुरुतां स्वाहा। ॐ ऐं ह्रीं क्लीं श्रीं पञ्चदेवाय सदः फलप्रदायकाय महाशक्तये लम्बोदर त्रिनयन गरुत्मत कमलासन तपन देवाय च सर्वदुःखं दारिद्र्यं च दूरय नित्यं धनराशिं स्वास्थ्यं सौभाग्यं यशः तेजः शान्तिं च ददतु गृहे नित्यभोगं नित्यलाभं विस्तारय मम पञ्चलाभं सदा सिद्धिं च मयि कुरुतां स्वाहा। ॐ ऐं ह्रीं क्लीं श्रीं पञ्चदेवाय सदः फलप्रदायकाय महाशक्तये लम्बोदर त्रिनयन गरुत्मत कमलासन तपन देवाय च सर्वदुःखं दारिद्र्यं च दूरय नित्यं धनराशिं स्वास्थ्यं सौभाग्यं यशः तेजः शान्तिं च ददतु गृहे नित्यभोगं नित्यलाभं विस्तारय मम पञ्चलाभं सदा सिद्धिं च मयि कुरुतां स्वाहा। ॐ ऐं ह्रीं क्लीं श्रीं पञ्चदेवाय सदः फलप्रदायकाय महाशक्तये लम्बोदर त्रिनयन गरुत्मत कमलासन तपन देवाय च सर्वदुःखं दारिद्र्यं च दूरय नित्यं धनराशिं स्वास्थ्यं सौभाग्यं यशः तेजः शान्तिं च ददतु गृहे नित्यभोगं नित्यलाभं विस्तारय मम पञ्चलाभं सदा सिद्धिं च मयि कुरुतां स्वाहा। ॐ ऐं ह्रीं क्लीं श्रीं पञ्चदेवाय सदः फलप्रदायकाय महाशक्तये लम्बोदर त्रिनयन गरुत्मत कमलासन तपन देवाय च सर्वदुःखं दारिद्र्यं च दूरय नित्यं धनराशिं स्वास्थ्यं सौभाग्यं यशः तेजः शान्तिं च ददतु गृहे नित्यभोगं नित्यलाभं विस्तारय मम पञ्चलाभं सदा सिद्धिं च मयि कुरुतां स्वाहा।
ॐ ऐं ह्रीं क्लीं श्रीं पञ्चदेवाय सधः फलप्रदायकाय महाशक्तये लम्बोदर त्रिनयन गरुत्मत कमलासन तपन देवाय च सर्वदुःखं दारिद्र्यं च दूरय दूरय नित्यं धनराशिं स्वास्थ्यं सौभाग्यं यशः तेजः शान्तिं च ददतु ददतु गृहे नित्यभोगं नित्यलाभं विस्तारय विस्तारय मम पञ्चलाभं सदा सिद्धिं च मयि कुरुतां स्वाहा। ॐ ऐं ह्रीं क्लीं श्रीं पञ्चदेवाय सधः फलप्रदायकाय महाशक्तये लम्बोदर त्रिनयन गरुत्मत कमलासन तपन देवाय च सर्वदुःखं दारिद्र्यं च दूरय दूरय नित्यं धनराशिं स्वास्थ्यं सौभाग्यं यशः तेजः शान्तिं च ददतु ददतु गृहे नित्यभोगं नित्यलाभं विस्तारय विस्तारय मम पञ्चलाभं सदा सिद्धिं च मयि कुरुतां स्वाहा। ॐ ऐं ह्रीं क्लीं श्रीं पञ्चदेवाय सधः फलप्रदायकाय महाशक्तये लम्बोदर त्रिनयन गरुत्मत कमलासन तपन देवाय च सर्वदुःखं दारिद्र्यं च दूरय दूरय नित्यं धनराशिं स्वास्थ्यं सौभाग्यं यशः तेजः शान्तिं च ददतु ददतु गृहे नित्यभोगं नित्यलाभं विस्तारय विस्तारय मम पञ्चलाभं सदा सिद्धिं च मयि कुरुतां स्वाहा। ॐ ऐं ह्रीं क्लीं श्रीं पञ्चदेवाय सधः फलप्रदायकाय महाशक्तये लम्बोदर त्रिनयन गरुत्मत कमलासन तपन देवाय च सर्वदुःखं दारिद्र्यं च दूरय दूरय नित्यं धनराशिं स्वास्थ्यं सौभाग्यं यशः तेजः शान्तिं च ददतु ददतु गृहे नित्यभोगं नित्यलाभं विस्तारय विस्तारय मम पञ्चलाभं सदा सिद्धिं च मयि कुरुतां स्वाहा। ॐ ऐं ह्रीं क्लीं श्रीं पञ्चदेवाय सधः फलप्रदायकाय महाशक्तये लम्बोदर त्रिनयन गरुत्मत कमलासन तपन देवाय च सर्वदुःखं दारिद्र्यं च दूरय दूरय नित्यं धनराशिं स्वास्थ्यं सौभाग्यं यशः तेजः शान्तिं च ददतु ददतु गृहे नित्यभोगं नित्यलाभं विस्तारय विस्तारय मम पञ्चलाभं सदा सिद्धिं च मयि कुरुतां स्वाहा। ॐ ऐं ह्रीं क्लीं श्रीं पञ्चदेवाय सधः फलप्रदायकाय महाशक्तये लम्बोदर त्रिनयन गरुत्मत कमलासन तपन देवाय च सर्वदुःखं दारिद्र्यं च दूरय दूरय नित्यं धनराशिं स्वास्थ्यं सौभाग्यं यशः तेजः शान्तिं च ददतु ददतु गृहे नित्यभोगं नित्यलाभं विस्तारय विस्तारय मम पञ्चलाभं सदा सिद्धिं च मयि कुरुतां स्वाहा। ॐ ऐं ह्रीं क्लीं श्रीं पञ्चदेवाय सधः फलप्रदायकाय महाशक्तये लम्बोदर त्रिनयन गरुत्मत कमलासन तपन देवाय च सर्वदुःखं दारिद्र्यं च दूरय दूरय नित्यं धनराशिं स्वास्थ्यं सौभाग्यं यशः तेजः शान्तिं च ददतु ददतु गृहे नित्यभोगं नित्यलाभं विस्तारय विस्तारय मम पञ्चलाभं सदा सिद्धिं च मयि कुरुतां स्वाहा। ॐ ऐं ह्रीं क्लीं श्रीं पञ्चदेवाय सधः फलप्रदायकाय महाशक्तये लम्बोदर त्रिनयन गरुत्मत कमलासन तपन देवाय च सर्वदुःखं दारिद्र्यं च दूरय दूरय नित्यं धनराशिं स्वास्थ्यं सौभाग्यं यशः तेजः शान्तिं च ददतु ददतु गृहे नित्यभोगं नित्यलाभं विस्तारय विस्तारय मम पञ्चलाभं सदा सिद्धिं च मयि कुरुतां
कुरुतां स्वाहा। ॐ ऐं ह्रीं क्लीं श्रीं पञ्चदेवाय सधः फलप्रदायकाय महाशक्तये लम्बोदर त्रिनयन गरुत्मत कमलासन तपन देवाय च सर्वदुःखं दारिद्र्यं च दूरय दूरय नित्यं धनराशिं स्वास्थ्यं सौभाग्यं यशः तेजः शान्तिं च ददतु ददतु गृहे नित्यभोगं नित्यलाभं विस्तारय विस्तारय मम पञ्चलाभं सधः सिद्धिं च मयि कुरुतां कुरुतां स्वाहा। ॐ ऐं ह्रीं क्लीं श्रीं पञ्चदेवाय सधः फलप्रदायकाय महाशक्तये लम्बोदर त्रिनयन गरुत्मत कमलासन तपन देवाय च सर्वदुःखं दारिद्र्यं च दूरय दूरय नित्यं धनराशिं स्वास्थ्यं सौभाग्यं यशः तेजः शान्तिं च ददतु ददतु गृहे नित्यभोगं नित्यलाभं विस्तारय विस्तारय मम पञ्चलाभं सधः सिद्धिं च मयि कुरुतां कुरुतां स्वाहा। ॐ ऐं ह्रीं क्लीं श्रीं पञ्चदेवाय सधः फलप्रदायकाय महाशक्तये लम्बोदर त्रिनयन गरुत्मत कमलासन तपन देवाय च सर्वदुःखं दारिद्र्यं च दूरय दूरय नित्यं धनराशिं स्वास्थ्यं सौभाग्यं यशः तेजः शान्तिं च ददतु ददतु गृहे नित्यभोगं नित्यलाभं विस्तारय विस्तारय मम पञ्चलाभं सधः सिद्धिं च मयि कुरुतां कुरुतां स्वाहा। ॐ ऐं ह्रीं क्लीं श्रीं पञ्चदेवाय सधः फलप्रदायकाय महाशक्तये लम्बोदर त्रिनयन गरुत्मत कमलासन तपन देवाय च सर्वदुःखं दारिद्र्यं च दूरय दूरय नित्यं धनराशिं स्वास्थ्यं सौभाग्यं यशः तेजः शान्तिं च ददतु ददतु गृहे नित्यभोगं नित्यलाभं विस्तारय विस्तारय मम पञ्चलाभं सधः सिद्धिं च मयि कुरुतां कुरुतां स्वाहा। ॐ ऐं ह्रीं क्लीं श्रीं पञ्चदेवाय सधः फलप्रदायकाय महाशक्तये लम्बोदर त्रिनयन गरुत्मत कमलासन तपन देवाय च सर्वदुःखं दारिद्र्यं च दूरय दूरय नित्यं धनराशिं स्वास्थ्यं सौभाग्यं यशः तेजः शान्तिं च ददतु ददतु गृहे नित्यभोगं नित्यलाभं विस्तारय विस्तारय मम पञ्चलाभं सधः सिद्धिं च मयि कुरुतां कुरुतां स्वाहा। ॐ ऐं ह्रीं क्लीं श्रीं पञ्चदेवाय सधः फलप्रदायकाय महाशक्तये लम्बोदर त्रिनयन गरुत्मत कमलासन तपन देवाय च सर्वदुःखं दारिद्र्यं च दूरय दूरय नित्यं धनराशिं स्वास्थ्यं सौभाग्यं यशः तेजः शान्तिं च ददतु ददतु गृहे नित्यभोगं नित्यलाभं विस्तारय विस्तारय मम पञ्चलाभं सधः सिद्धिं च मयि कुरुतां कुरुतां स्वाहा। ॐ ऐं ह्रीं क्लीं श्रीं पञ्चदेवाय सधः फलप्रदायकाय महाशक्तये लम्बोदर त्रिनयन गरुत्मत कमलासन तपन देवाय च सर्वदुःखं दारिद्र्यं च दूरय दूरय नित्यं धनराशिं स्वास्थ्यं सौभाग्यं यशः तेजः शान्तिं च ददतु ददतु गृहे नित्यभोगं नित्यलाभं विस्तारय विस्तारय मम पञ्चलाभं सधः सिद्धिं च मयि कुरुतां कुरुतां स्वाहा। ॐ ऐं ह्रीं
क्लीं श्रीं पंचदेवाय सदः फलप्रदायकाय महाशक्तये लंबोदर त्रिनयन गरुत्मत कमलासन तपन देवाय च सर्वदुःखं दारिद्र्यं च दूरय दूरय नित्यं धनराशिं स्वास्थ्यं सौभाग्यं यशः तेजः शान्तिं च ददतु ददतु गृहे नित्यभोगं नित्यलाभं विस्तारय विस्तारय मम पंचलाभं सदः सिद्धिं च मयि कुरुतां कुरुतां स्वाहा। ॐ ऐं ह्रीं क्लीं श्रीं पंचदेवाय सदः फलप्रदायकाय महाशक्तये लंबोदर त्रिनयन गरुत्मत कमलासन तपन देवाय च सर्वदुःखं दारिद्र्यं च दूरय दूरय नित्यं धनराशिं स्वास्थ्यं सौभाग्यं यशः तेजः शान्तिं च ददतु ददतु गृहे नित्यभोगं नित्यलाभं विस्तारय विस्तारय मम पंचलाभं सदः सिद्धिं च मयि कुरुतां कुरुतां स्वाहा। ॐ ऐं ह्रीं क्लीं श्रीं पंचदेवाय सदः फलप्रदायकाय महाशक्तये लंबोदर त्रिनयन गरुत्मत कमलासन तपन देवाय च सर्वदुःखं दारिद्र्यं च दूरय दूरय नित्यं धनराशिं स्वास्थ्यं सौभाग्यं यशः तेजः शान्तिं च ददतु ददतु गृहे नित्यभोगं नित्यलाभं विस्तारय विस्तारय मम पंचलाभं सदः सिद्धिं च मयि कुरुतां कुरुतां स्वाहा। ॐ ऐं ह्रीं क्लीं श्रीं पंचदेवाय सदः फलप्रदायकाय महाशक्तये लंबोदर त्रिनयन गरुत्मत कमलासन तपन देवाय च सर्वदुःखं दारिद्र्यं च दूरय दूरय नित्यं धनराशिं स्वास्थ्यं सौभाग्यं यशः तेजः शान्तिं च ददतु ददतु गृहे नित्यभोगं नित्यलाभं विस्तारय विस्तारय मम पंचलाभं सदः सिद्धिं च मयि कुरुतां कुरुतां स्वाहा। ॐ ऐं ह्रीं क्लीं श्रीं पंचदेवाय सदः फलप्रदायकाय महाशक्तये लंबोदर त्रिनयन गरुत्मत कमलासन तपन देवाय च सर्वदुःखं दारिद्र्यं च दूरय दूरय नित्यं धनराशिं स्वास्थ्यं सौभाग्यं यशः तेजः शान्तिं च ददतु ददतु गृहे नित्यभोगं नित्यलाभं विस्तारय विस्तारय मम पंचलाभं सदः सिद्धिं च मयि कुरुतां कुरुतां स्वाहा। ॐ ऐं ह्रीं क्लीं श्रीं पंचदेवाय सदः फलप्रदायकाय महाशक्तये लंबोदर त्रिनयन गरुत्मत कमलासन तपन देवाय च सर्वदुःखं दारिद्र्यं च दूरय दूरय नित्यं धनराशिं स्वास्थ्यं सौभाग्यं यशः तेजः शान्तिं च ददतु ददतु गृहे नित्यभोगं नित्यलाभं विस्तारय विस्तारय मम पंचलाभं सदः सिद्धिं च मयि कुरुतां कुरुतां स्वाहा। ॐ ऐं ह्रीं क्लीं श्रीं पंचदेवाय सदः फलप्रदायकाय महाशक्तये लंबोदर त्रिनयन गरुत्मत कमलासन तपन देवाय च सर्वदुःखं दारिद्र्यं च दूरय दूरय नित्यं धनराशिं स्वास्थ्यं सौभाग्यं यशः तेजः शान्तिं च ददतु ददतु गृहे नित्यभोगं नित्यलाभं विस्तारय विस्तारय मम पंचलाभं सदः सिद्धिं च मयि कुरुतां कुरुतां स्वाहा। ॐ ऐं ह्रीं क्लीं श्रीं पंचदेवाय सदः फलप्रदायकाय महाशक्तये लंबोदर त्रिनयन गरुत्मत कमलासन तपन देवाय च सर्वदुःखं दारिद्र्यं च दूरय दूरय नित्यं धनराशिं स्वास्थ्यं सौभाग्यं यशः तेजः शान्तिं च ददतु ददतु गृहे नित्यभोगं नित्यलाभं विस्तारय विस्तारय मम पंचलाभं सदः सिद्धिं च मयि कुरुतां कुरुतां स्वाहा। ॐ
ह्रीं क्लीं श्रीं पञ्चदेवाय सदः फलप्रदायकाय महाशक्तये लम्बोदर त्रिनयन गरुत्मत कमलासन तपन देवाय च सर्वदुःखं दारिद्र्यं च दूरय दूरय नित्यं धनराशिं स्वास्थ्यं सौभाग्यं यशः तेजः शान्तिं च ददतु ददतु गृहे नित्यभोगं नित्यलाभं विस्तारय विस्तारय मम पञ्चलाभं सदः सिद्धिं च मयि कुरुतां कुरुतां स्वाहा। ॐ ऐं ह्रीं क्लीं श्रीं पञ्चदेवाय सदः फलप्रदायकाय महाशक्तये लम्बोदर त्रिनयन गरुत्मत कमलासन तपन देवाय च सर्वदुःखं दारिद्र्यं च दूरय दूरय नित्यं धनराशिं स्वास्थ्यं सौभाग्यं यशः तेजः शान्तिं च ददतु ददतु गृहे नित्यभोगं नित्यलाभं विस्तारय विस्तारय मम पञ्चलाभं सदः सिद्धिं च मयि कुरुतां कुरुतां स्वाहा। ॐ ऐं ह्रीं क्लीं श्रीं पञ्चदेवाय सदः फलप्रदायकाय महाशक्तये लम्बोदर त्रिनयन गरुत्मत कमलासन तपन देवाय च सर्वदुःखं दारिद्र्यं च दूरय दूरय नित्यं धनराशिं स्वास्थ्यं सौभाग्यं यशः तेजः शान्तिं च ददतु ददतु गृहे नित्यभोगं नित्यलाभं विस्तारय विस्तारय मम पञ्चलाभं सदः सिद्धिं च मयि कुरुतां कुरुतां स्वाहा। ॐ ऐं ह्रीं क्लीं श्रीं पञ्चदेवाय सदः फलप्रदायकाय महाशक्तये लम्बोदर त्रिनयन गरुत्मत कमलासन तपन देवाय च सर्वदुःखं दारिद्र्यं च दूरय दूरय नित्यं धनराशिं स्वास्थ्यं सौभाग्यं यशः तेजः शान्तिं च ददतु ददतु गृहे नित्यभोगं नित्यलाभं विस्तारय विस्तारय मम पञ्चलाभं सदः सिद्धिं च मयि कुरुतां कुरुतां स्वाहा। ॐ ऐं ह्रीं क्लीं श्रीं पञ्चदेवाय सदः फलप्रदायकाय महाशक्तये लम्बोदर त्रिनयन गरुत्मत कमलासन तपन देवाय च सर्वदुःखं दारिद्र्यं च दूरय दूरय नित्यं धनराशिं स्वास्थ्यं सौभाग्यं यशः तेजः शान्तिं च ददतु ददतु गृहे नित्यभोगं नित्यलाभं विस्तारय विस्तारय मम पञ्चलाभं सदः सिद्धिं च मयि कुरुतां कुरुतां स्वाहा। ॐ ऐं ह्रीं क्लीं श्रीं पञ्चदेवाय सदः फलप्रदायकाय महाशक्तये लम्बोदर त्रिनयन गरुत्मत कमलासन तपन देवाय च सर्वदुःखं दारिद्र्यं च दूरय दूरय नित्यं धनराशिं स्वास्थ्यं सौभाग्यं यशः तेजः शान्तिं च ददतु ददतु गृहे नित्यभोगं नित्यलाभं विस्तारय विस्तारय मम पञ्चलाभं सदः सिद्धिं च मयि कुरुतां कुरुतां स्वाहा। ॐ ऐं ह्रीं क्लीं श्रीं पञ्चदेवाय सदः फलप्रदायकाय महाशक्तये लम्बोदर त्रिनयन गरुत्मत कमलासन तपन देवाय च सर्वदुःखं दारिद्र्यं च दूरय दूरय नित्यं धनराशिं स्वास्थ्यं सौभाग्यं यशः तेजः शान्तिं च ददतु ददतु गृहे नित्यभोगं नित्यलाभं विस्तारय विस्तारय मम पञ्चलाभं सदः सिद्धिं च मयि कुरुतां कुरुतां स्वाहा। ॐ ऐं ह्रीं क्लीं श्रीं पञ्चदेवाय सदः फलप्रदायकाय महाशक्तये लम्बोदर त्रिनयन गरुत्मत कमलासन तपन देवाय च सर्वदुःखं दारिद्र्यं च दूरय दूरय नित्यं धनराशिं स्वास्थ्यं सौभाग्यं यशः तेजः शान्तिं च ददतु ददतु गृहे नित्यभोगं नित्यलाभं विस्तारय विस्तारय मम पञ्चलाभं सदः सिद्धिं च मयि कुरुतां कुरुतां स्वाहा।
ॐ ऐं ह्रीं क्लीं श्रीं पञ्चदेवाय सदः फलप्रदायकाय महाशक्तये लम्बोदर त्रिनयन गरुत्मत कमलासन तपन देवाय च सर्वदुःखं दारिद्र्यं च दूरय दूरय नित्यं धनराशिं स्वास्थ्यं सौभाग्यं यशः तेजः शान्तिं च ददतु ददतु गृहे नित्यभोगं नित्यलाभं विस्तारय विस्तारय मम पञ्चलाभं सदः सिद्धिं च मयि कुरुतां कुरुतां स्वाहा। ॐ ऐं ह्रीं क्लीं श्रीं पञ्चदेवाय सदः फलप्रदायकाय महाशक्तये लम्बोदर त्रिनयन गरुत्मत कमलासन तपन देवाय च सर्वदुःखं दारिद्र्यं च दूरय दूरय नित्यं धनराशिं स्वास्थ्यं सौभाग्यं यशः तेजः शान्तिं च ददतु ददतु गृहे नित्यभोगं नित्यलाभं विस्तारय विस्तारय मम पञ्चलाभं सदः सिद्धिं च मयि कुरुतां कुरुतां स्वाहा। ॐ ऐं ह्रीं क्लीं श्रीं पञ्चदेवाय सदः फलप्रदायकाय महाशक्तये लम्बोदर त्रिनयन गरुत्मत कमलासन तपन देवाय च सर्वदुःखं दारिद्र्यं च दूरय दूरय नित्यं धनराशिं स्वास्थ्यं सौभाग्यं यशः तेजः शान्तिं च ददतु ददतु गृहे नित्यभोगं नित्यलाभं विस्तारय विस्तारय मम पञ्चलाभं सदः सिद्धिं च मयि कुरुतां कुरुतां स्वाहा। ॐ ऐं ह्रीं क्लीं श्रीं पञ्चदेवाय सदः फलप्रदायकाय महाशक्तये लम्बोदर त्रिनयन गरुत्मत कमलासन तपन देवाय च सर्वदुःखं दारिद्र्यं च दूरय दूरय नित्यं धनराशिं स्वास्थ्यं सौभाग्यं यशः तेजः शान्तिं च ददतु ददतु गृहे नित्यभोगं नित्यलाभं विस्तारय विस्तारय मम पञ्चलाभं सदः सिद्धिं च मयि कुरुतां कुरुतां स्वाहा। ॐ ऐं ह्रीं क्लीं श्रीं पञ्चदेवाय सदः फलप्रदायकाय महाशक्तये लम्बोदर त्रिनयन गरुत्मत कमलासन तपन देवाय च सर्वदुःखं दारिद्र्यं च दूरय दूरय नित्यं धनराशिं स्वास्थ्यं सौभाग्यं यशः तेजः शान्तिं च ददतु ददतु गृहे नित्यभोगं नित्यलाभं विस्तारय विस्तारय मम पञ्चलाभं सदः सिद्धिं च मयि कुरुतां कुरुतां स्वाहा। ॐ ऐं ह्रीं क्लीं श्रीं पञ्चदेवाय सदः फलप्रदायकाय महाशक्तये लम्बोदर त्रिनयन गरुत्मत कमलासन तपन देवाय च सर्वदुःखं दारिद्र्यं च दूरय दूरय नित्यं धनराशिं स्वास्थ्यं सौभाग्यं यशः तेजः शान्तिं च ददतु ददतु गृहे नित्यभोगं नित्यलाभं विस्तारय विस्तारय मम पञ्चलाभं सदः सिद्धिं च मयि कुरुतां कुरुतां स्वाहा। ॐ ऐं ह्रीं क्लीं श्रीं पञ्चदेवाय सदः फलप्रदायकाय महाशक्तये लम्बोदर त्रिनयन गरुत्मत कमलासन तपन देवाय च सर्वदुःखं दारिद्र्यं च दूरय दूरय नित्यं धनराशिं स्वास्थ्यं सौभाग्यं यशः तेजः शान्तिं च ददतु ददतु गृहे नित्यभोगं नित्यलाभं विस्तारय विस्तारय मम पञ्चलाभं सदः सिद्धिं च मयि कुरुतां कुरुतां स्वाहा। ॐ ऐं ह्रीं क्लीं श्रीं पञ्चदेवाय सदः फलप्रदायकाय महाशक्तये लम्बोदर त्रिनयन गरुत्मत कमलासन तपन देवाय च सर्वदुःखं दारिद्र्यं च दूरय दूरय नित्यं धनराशिं स्वास्थ्यं सौभाग्यं यशः तेजः शान्तिं च ददतु ददतु गृहे नित्यभोगं नित्यलाभं विस्तारय विस्तारय मम पञ्चलाभं सदः सिद्धिं च मयि कुरुतां कुरुतां
कुरुतां स्वाहा। ॐ ऐं ह्रीं क्लीं श्रीं पञ्चदेवाय सदः फलप्रदायकाय महाशक्तये लम्बोदर त्रिनयन गरुत्मत कमलासन तपन देवाय च सर्वदुःखं दारिद्र्यं च दूरय दूरय नित्यं धनराशिं स्वास्थ्यं सौभाग्यं यशः तेजः शान्तिं च ददतु ददतु गृहे नित्यभोगं नित्यलाभं विस्तारय विस्तारय मम पञ्चलाभं सदः सिद्धिं च मयि कुरुतां स्वाहा। ॐ ऐं ह्रीं क्लीं श्रीं पञ्चदेवाय सदः फलप्रदायकाय महाशक्तये लम्बोदर त्रिनयन गरुत्मत कमलासन तपन देवाय च सर्वदुःखं दारिद्र्यं च दूरय दूरय नित्यं धनराशिं स्वास्थ्यं सौभाग्यं यशः तेजः शान्तिं च ददतु ददतु गृहे नित्यभोगं नित्यलाभं विस्तारय विस्तारय मम पञ्चलाभं सदः सिद्धिं च मयि कुरुतां स्वाहा। ॐ ऐं ह्रीं क्लीं श्रीं पञ्चदेवाय सदः फलप्रदायकाय महाशक्तये लम्बोदर त्रिनयन गरुत्मत कमलासन तपन देवाय च सर्वदुःखं दारिद्र्यं च दूरय दूरय नित्यं धनराशिं स्वास्थ्यं सौभाग्यं यशः तेजः शान्तिं च ददतु ददतु गृहे नित्यभोगं नित्यलाभं विस्तारय विस्तारय मम पञ्चलाभं सदः सिद्धिं च मयि कुरुतां स्वाहा। ॐ ऐं ह्रीं क्लीं श्रीं पञ्चदेवाय सदः फलप्रदायकाय महाशक्तये लम्बोदर त्रिनयन गरुत्मत कमलासन तपन देवाय च सर्वदुःखं दारिद्र्यं च दूरय दूरय नित्यं धनराशिं स्वास्थ्यं सौभाग्यं यशः तेजः शान्तिं च ददतु ददतु गृहे नित्यभोगं नित्यलाभं विस्तारय विस्तारय मम पञ्चलाभं सदः सिद्धिं च मयि कुरुतां स्वाहा। ॐ ऐं ह्रीं क्लीं श्रीं पञ्चदेवाय सदः फलप्रदायकाय महाशक्तये लम्बोदर त्रिनयन गरुत्मत कमलासन तपन देवाय च सर्वदुःखं दारिद्र्यं च दूरय दूरय नित्यं धनराशिं स्वास्थ्यं सौभाग्यं यशः तेजः शान्तिं च ददतु ददतु गृहे नित्यभोगं नित्यलाभं विस्तारय विस्तारय मम पञ्चलाभं सदः सिद्धिं च मयि कुरुतां स्वाहा। ॐ ऐं ह्रीं क्लीं श्रीं पञ्चदेवाय सदः फलप्रदायकाय महाशक्तये लम्बोदर त्रिनयन गरुत्मत कमलासन तपन देवाय च सर्वदुःखं दारिद्र्यं च दूरय दूरय नित्यं धनराशिं स्वास्थ्यं सौभाग्यं यशः तेजः शान्तिं च ददतु ददतु गृहे नित्यभोगं नित्यलाभं विस्तारय विस्तारय मम पञ्चलाभं सदः सिद्धिं च मयि कुरुतां स्वाहा। ॐ ऐं ह्रीं क्लीं श्रीं पञ्चदेवाय सदः फलप्रदायकाय महाशक्तये लम्बोदर त्रिनयन गरुत्मत कमलासन तपन देवाय च सर्वदुःखं दारिद्र्यं च दूरय दूरय नित्यं धनराशिं स्वास्थ्यं सौभाग्यं यशः तेजः शान्तिं च ददतु ददतु गृहे नित्यभोगं नित्यलाभं विस्तारय विस्तारय मम पञ्चलाभं सदः सिद्धिं च मयि कुरुतां स्वाहा। ॐ ऐं ह्रीं
क्लीं श्रीं पञ्चदेवाय सदः फलप्रदायकाय महाशक्तये लम्बोदर त्रिनयन गरुत्मत कमलासन तपन देवाय च सर्वदुःखं दारिद्र्यं च दूरय दूरय नित्यं धनराशिं स्वास्थ्यं सौभाग्यं यशः तेजः शान्तिं च ददतु ददतु गृहे नित्यभोगं नित्यलाभं विस्तारय विस्तारय मम पञ्चलाभं सदा सिद्धिं च मयि कुरुतां कुरुतां स्वाहा। ॐ ऐं ह्रीं क्लीं श्रीं पञ्चदेवाय सदः फलप्रदायकाय महाशक्तये लम्बोदर त्रिनयन गरुत्मत कमलासन तपन देवाय च सर्वदुःखं दारिद्र्यं च दूरय दूरय नित्यं धनराशिं स्वास्थ्यं सौभाग्यं यशः तेजः शान्तिं च ददतु ददतु गृहे नित्यभोगं नित्यलाभं विस्तारय विस्तारय मम पञ्चलाभं सदा सिद्धिं च मयि कुरुतां कुरुतां स्वाहा। ॐ ऐं ह्रीं क्लीं श्रीं पञ्चदेवाय सदः फलप्रदायकाय महाशक्तये लम्बोदर त्रिनयन गरुत्मत कमलासन तपन देवाय च सर्वदुःखं दारिद्र्यं च दूरय दूरय नित्यं धनराशिं स्वास्थ्यं सौभाग्यं यशः तेजः शान्तिं च ददतु ददतु गृहे नित्यभोगं नित्यलाभं विस्तारय विस्तारय मम पञ्चलाभं सदा सिद्धिं च मयि कुरुतां कुरुतां स्वाहा। ॐ ऐं ह्रीं क्लीं श्रीं पञ्चदेवाय सदः फलप्रदायकाय महाशक्तये लम्बोदर त्रिनयन गरुत्मत कमलासन तपन देवाय च सर्वदुःखं दारिद्र्यं च दूरय दूरय नित्यं धनराशिं स्वास्थ्यं सौभाग्यं यशः तेजः शान्तिं च ददतु ददतु गृहे नित्यभोगं नित्यलाभं विस्तारय विस्तारय मम पञ्चलाभं सदा सिद्धिं च मयि कुरुतां कुरुतां स्वाहा। ॐ ऐं ह्रीं क्लीं श्रीं पञ्चदेवाय सदः फलप्रदायकाय महाशक्तये लम्बोदर त्रिनयन गरुत्मत कमलासन तपन देवाय च सर्वदुःखं दारिद्र्यं च दूरय दूरय नित्यं धनराशिं स्वास्थ्यं सौभाग्यं यशः तेजः शान्तिं च ददतु ददतु गृहे नित्यभोगं नित्यलाभं विस्तारय विस्तारय मम पञ्चलाभं सदा सिद्धिं च मयि कुरुतां कुरुतां स्वाहा। ॐ ऐं ह्रीं क्लीं श्रीं पञ्चदेवाय सदः फलप्रदायकाय महाशक्तये लम्बोदर त्रिनयन गरुत्मत कमलासन तपन देवाय च सर्वदुःखं दारिद्र्यं च दूरय दूरय नित्यं धनराशिं स्वास्थ्यं सौभाग्यं यशः तेजः शान्तिं च ददतु ददतु गृहे नित्यभोगं नित्यलाभं विस्तारय विस्तारय मम पञ्चलाभं सदा सिद्धिं च मयि कुरुतां कुरुतां स्वाहा। ॐ ऐं ह्रीं क्लीं श्रीं पञ्चदेवाय सदः फलप्रदायकाय महाशक्तये लम्बोदर त्रिनयन गरुत्मत कमलासन तपन देवाय च सर्वदुःखं दारिद्र्यं च दूरय दूरय नित्यं धनराशिं स्वास्थ्यं सौभाग्यं यशः तेजः शान्तिं च ददतु ददतु गृहे नित्यभोगं नित्यलाभं विस्तारय विस्तारय मम पञ्चलाभं सदा सिद्धिं च मयि कुरुतां कुरुतां स्वाहा। ॐ ऐं ह्रीं क्लीं श्रीं पञ्चदेवाय सदः फलप्रदायकाय महाशक्तये लम्बोदर त्रिनयन गरुत्मत कमलासन तपन देवाय च सर्वदुःखं दारिद्र्यं च दूरय दूरय नित्यं धनराशिं स्वास्थ्यं सौभाग्यं यशः तेजः शान्तिं च ददतु ददतु गृहे नित्यभोगं नित्यलाभं विस्तारय विस्तारय मम पञ्चलाभं सदा सिद्धिं च मयि कुरुतां कुरुतां स्वाहा। ॐ
ऐं ह्रीं क्लीं श्रीं पञ्चदेवाय सधः फलप्रदायकाय महाशक्तये लम्बोदर त्रिनयन गरुत्मत कमलासन तपन देवाय च सर्वदुःखं दारिद्र्यं च दूरय दूरय नित्यं धनराशिं स्वास्थ्यं सौभाग्यं यशः तेजः शान्तिं च ददतु ददतु गृहे नित्यभोगं नित्यलाभं विस्तारय विस्तारय मम पञ्चलाभं सधः सिद्धिं च मयि कुरुतां कुरुतां स्वाहा। ॐ ऐं ह्रीं क्लीं श्रीं पञ्चदेवाय सधः फलप्रदायकाय महाशक्तये लम्बोदर त्रिनयन गरुत्मत कमलासन तपन देवाय च सर्वदुःखं दारिद्र्यं च दूरय दूरय नित्यं धनराशिं स्वास्थ्यं सौभाग्यं यशः तेजः शान्तिं च ददतु ददतु गृहे नित्यभोगं नित्यलाभं विस्तारय विस्तारय मम पञ्चलाभं सधः सिद्धिं च मयि कुरुतां कुरुतां स्वाहा। ॐ ऐं ह्रीं क्लीं श्रीं पञ्चदेवाय सधः फलप्रदायकाय महाशक्तये लम्बोदर त्रिनयन गरुत्मत कमलासन तपन देवाय च सर्वदुःखं दारिद्र्यं च दूरय दूरय नित्यं धनराशिं स्वास्थ्यं सौभाग्यं यशः तेजः शान्तिं च ददतु ददतु गृहे नित्यभोगं नित्यलाभं विस्तारय विस्तारय मम पञ्चलाभं सधः सिद्धिं च मयि कुरुतां कुरुतां स्वाहा। ॐ ऐं ह्रीं क्लीं श्रीं पञ्चदेवाय सधः फलप्रदायकाय महाशक्तये लम्बोदर त्रिनयन गरुत्मत कमलासन तपन देवाय च सर्वदुःखं दारिद्र्यं च दूरय दूरय नित्यं धनराशिं स्वास्थ्यं सौभाग्यं यशः तेजः शान्तिं च ददतु ददतु गृहे नित्यभोगं नित्यलाभं विस्तारय विस्तारय मम पञ्चलाभं सधः सिद्धिं च मयि कुरुतां कुरुतां स्वाहा। ॐ ऐं ह्रीं क्लीं श्रीं पञ्चदेवाय सधः फलप्रदायकाय महाशक्तये लम्बोदर त्रिनयन गरुत्मत कमलासन तपन देवाय च सर्वदुःखं दारिद्र्यं च दूरय दूरय नित्यं धनराशिं स्वास्थ्यं सौभाग्यं यशः तेजः शान्तिं च ददतु ददतु गृहे नित्यभोगं नित्यलाभं विस्तारय विस्तारय मम पञ्चलाभं सधः सिद्धिं च मयि कुरुतां कुरुतां स्वाहा। ॐ ऐं ह्रीं क्लीं श्रीं पञ्चदेवाय सधः फलप्रदायकाय महाशक्तये लम्बोदर त्रिनयन गरुत्मत कमलासन तपन देवाय च सर्वदुःखं दारिद्र्यं च दूरय दूरय नित्यं धनराशिं स्वास्थ्यं सौभाग्यं यशः तेजः शान्तिं च ददतु ददतु गृहे नित्यभोगं नित्यलाभं विस्तारय विस्तारय मम पञ्चलाभं सधः सिद्धिं च मयि कुरुतां कुरुतां स्वाहा। ॐ ऐं ह्रीं क्लीं श्रीं पञ्चदेवाय सधः फलप्रदायकाय महाशक्तये लम्बोदर त्रिनयन गरुत्मत कमलासन तपन देवाय च सर्वदुःखं दारिद्र्यं च दूरय दूरय नित्यं धनराशिं स्वास्थ्यं सौभाग्यं यशः तेजः शान्तिं च ददतु ददतु गृहे नित्यभोगं नित्यलाभं विस्तारय विस्तारय मम पञ्चलाभं सधः सिद्धिं च मयि कुरुतां कुरुतां स्वाहा। ॐ ऐं ह्रीं क्लीं श्रीं पञ्चदेवाय सधः फलप्रदायकाय महाशक्तये लम्बोदर त्रिनयन गरुत्मत कमलासन तपन देवाय च सर्वदुःखं दारिद्र्यं च दूरय दूरय नित्यं धनराशिं स्वास्थ्यं सौभाग्यं यशः तेजः शान्तिं च ददतु ददतु गृहे नित्यभोगं नित्यलाभं विस्तारय विस्तारय मम पञ्चलाभं सधः सिद्धिं च मयि कुरुतां कुरुतां स्वाहा।
ॐ ऐं ह्रीं क्लीं श्रीं पञ्चदेवाय सधः फलप्रदायकाय महाशक्तये लम्बोदर त्रिनयन गरुत्मत कमलासन तपन देवाय च सर्वदुःखं दारिद्र्यं च दूरय दूरय नित्यं धनराशिं स्वास्थ्यं सौभाग्यं यशः तेजः शान्तिं च ददतु ददतु गृहे नित्यभोगं नित्यलाभं विस्तारय विस्तारय मम पञ्चलाभं सदा सिद्धिं च मयि कुरुतां स्वाहा। ॐ ऐं ह्रीं क्लीं श्रीं पञ्चदेवाय सधः फलप्रदायकाय महाशक्तये लम्बोदर त्रिनयन गरुत्मत कमलासन तपन देवाय च सर्वदुःखं दारिद्र्यं च दूरय दूरय नित्यं धनराशिं स्वास्थ्यं सौभाग्यं यशः तेजः शान्तिं च ददतु ददतु गृहे नित्यभोगं नित्यलाभं विस्तारय विस्तारय मम पञ्चलाभं सदा सिद्धिं च मयि कुरुतां स्वाहा। ॐ ऐं ह्रीं क्लीं श्रीं पञ्चदेवाय सधः फलप्रदायकाय महाशक्तये लम्बोदर त्रिनयन गरुत्मत कमलासन तपन देवाय च सर्वदुःखं दारिद्र्यं च दूरय दूरय नित्यं धनराशिं स्वास्थ्यं सौभाग्यं यशः तेजः शान्तिं च ददतु ददतु गृहे नित्यभोगं नित्यलाभं विस्तारय विस्तारय मम पञ्चलाभं सदा सिद्धिं च मयि कुरुतां स्वाहा। ॐ ऐं ह्रीं क्लीं श्रीं पञ्चदेवाय सधः फलप्रदायकाय महाशक्तये लम्बोदर त्रिनयन गरुत्मत कमलासन तपन देवाय च सर्वदुःखं दारिद्र्यं च दूरय दूरय नित्यं धनराशिं स्वास्थ्यं सौभाग्यं यशः तेजः शान्तिं च ददतु ददतु गृहे नित्यभोगं नित्यलाभं विस्तारय विस्तारय मम पञ्चलाभं सदा सिद्धिं च मयि कुरुतां स्वाहा। ॐ ऐं ह्रीं क्लीं श्रीं पञ्चदेवाय सधः फलप्रदायकाय महाशक्तये लम्बोदर त्रिनयन गरुत्मत कमलासन तपन देवाय च सर्वदुःखं दारिद्र्यं च दूरय दूरय नित्यं धनराशिं स्वास्थ्यं सौभाग्यं यशः तेजः शान्तिं च ददतु ददतु गृहे नित्यभोगं नित्यलाभं विस्तारय विस्तारय मम पञ्चलाभं सदा सिद्धिं च मयि कुरुतां स्वाहा। ॐ ऐं ह्रीं क्लीं श्रीं पञ्चदेवाय सधः फलप्रदायकाय महाशक्तये लम्बोदर त्रिनयन गरुत्मत कमलासन तपन देवाय च सर्वदुःखं दारिद्र्यं च दूरय दूरय नित्यं धनराशिं स्वास्थ्यं सौभाग्यं यशः तेजः शान्तिं च ददतु ददतु गृहे नित्यभोगं नित्यलाभं विस्तारय विस्तारय मम पञ्चलाभं सदा सिद्धिं च मयि कुरुतां स्वाहा। ॐ ऐं ह्रीं क्लीं श्रीं पञ्चदेवाय सधः फलप्रदायकाय महाशक्तये लम्बोदर त्रिनयन गरुत्मत कमलासन तपन देवाय च सर्वदुःखं दारिद्र्यं च दूरय दूरय नित्यं धनराशिं स्वास्थ्यं सौभाग्यं यशः तेजः शान्तिं च ददतु ददतु गृहे नित्यभोगं नित्यलाभं विस्तारय विस्तारय मम पञ्चलाभं सदा सिद्धिं च मयि कुरुतां स्वाहा। ॐ ऐं ह्रीं क्लीं श्रीं पञ्चदेवाय सधः फलप्रदायकाय महाशक्तये लम्बोदर त्रिनयन गरुत्मत कमलासन तपन देवाय च सर्वदुःखं दारिद्र्यं च दूरय दूरय नित्यं धनराशिं स्वास्थ्यं सौभाग्यं यशः तेजः शान्तिं च ददतु ददतु गृहे नित्यभोगं नित्यलाभं विस्तारय विस्तारय मम पञ्चलाभं सदा सिद्धिं च मयि कुरुतां
कुरुतां स्वाहा। ॐ ऐं ह्रीं क्लीं श्रीं पञ्चदेवाय सधः फलप्रदायकाय महाशक्तये लम्बोदर त्रिनयन गरुत्मत कमलासन तपन देवाय च सर्वदुःखं दारिद्र्यं च दूरय दूरय नित्यं धनराशिं स्वास्थ्यं सौभाग्यं यशः तेजः शान्तिं च ददतु ददतु गृहे नित्यभोगं नित्यलाभं विस्तारय विस्तारय मम पञ्चलाभं सधः सिद्धिं च मयि कुरुतां कुरुतां स्वाहा। ॐ ऐं ह्रीं क्लीं श्रीं पञ्चदेवाय सधः फलप्रदायकाय महाशक्तये लम्बोदर त्रिनयन गरुत्मत कमलासन तपन देवाय च सर्वदुःखं दारिद्र्यं च दूरय दूरय नित्यं धनराशिं स्वास्थ्यं सौभाग्यं यशः तेजः शान्तिं च ददतु ददतु गृहे नित्यभोगं नित्यलाभं विस्तारय विस्तारय मम पञ्चलाभं सधः सिद्धिं च मयि कुरुतां कुरुतां स्वाहा। ॐ ऐं ह्रीं क्लीं श्रीं पञ्चदेवाय सधः फलप्रदायकाय महाशक्तये लम्बोदर त्रिनयन गरुत्मत कमलासन तपन देवाय च सर्वदुःखं दारिद्र्यं च दूरय दूरय नित्यं धनराशिं स्वास्थ्यं सौभाग्यं यशः तेजः शान्तिं च ददतु ददतु गृहे नित्यभोगं नित्यलाभं विस्तारय विस्तारय मम पञ्चलाभं सधः सिद्धिं च मयि कुरुतां कुरुतां स्वाहा। ॐ ऐं ह्रीं क्लीं श्रीं पञ्चदेवाय सधः फलप्रदायकाय महाशक्तये लम्बोदर त्रिनयन गरुत्मत कमलासन तपन देवाय च सर्वदुःखं दारिद्र्यं च दूरय दूरय नित्यं धनराशिं स्वास्थ्यं सौभाग्यं यशः तेजः शान्तिं च ददतु ददतु गृहे नित्यभोगं नित्यलाभं विस्तारय विस्तारय मम पञ्चलाभं सधः सिद्धिं च मयि कुरुतां कुरुतां स्वाहा। ॐ ऐं ह्रीं क्लीं श्रीं पञ्चदेवाय सधः फलप्रदायकाय महाशक्तये लम्बोदर त्रिनयन गरुत्मत कमलासन तपन देवाय च सर्वदुःखं दारिद्र्यं च दूरय दूरय नित्यं धनराशिं स्वास्थ्यं सौभाग्यं यशः तेजः शान्तिं च ददतु ददतु गृहे नित्यभोगं नित्यलाभं विस्तारय विस्तारय मम पञ्चलाभं सधः सिद्धिं च मयि कुरुतां कुरुतां स्वाहा। ॐ ऐं ह्रीं क्लीं श्रीं पञ्चदेवाय सधः फलप्रदायकाय महाशक्तये लम्बोदर त्रिनयन गरुत्मत कमलासन तपन देवाय च सर्वदुःखं दारिद्र्यं च दूरय दूरय नित्यं धनराशिं स्वास्थ्यं सौभाग्यं यशः तेजः शान्तिं च ददतु ददतु गृहे नित्यभोगं नित्यलाभं विस्तारय विस्तारय मम पञ्चलाभं सधः सिद्धिं च मयि कुरुतां कुरुतां स्वाहा। ॐ ऐं ह्रीं क्लीं श्रीं पञ्चदेवाय सधः फलप्रदायकाय महाशक्तये लम्बोदर त्रिनयन गरुत्मत कमलासन तपन देवाय च सर्वदुःखं दारिद्र्यं च दूरय दूरय नित्यं धनराशिं स्वास्थ्यं सौभाग्यं यशः तेजः शान्तिं च ददतु ददतु गृहे नित्यभोगं नित्यलाभं विस्तारय विस्तारय मम पञ्चलाभं सधः सिद्धिं च मयि कुरुतां कुरुतां स्वाहा। ॐ ऐं ह्रीं क्लीं
श्रीं पंचदेवाय सधः फलप्रदायकाय महाशक्तये लंबोदर त्रिनयन गरुत्मत कमलासन तपन देवाय च सर्वदुःखं दारिद्र्यं च दूरय दूरय नित्यं धनराशिं स्वास्थ्यं सौभाग्यं यशः तेजः शान्तिं च ददतु ददतु गृहे नित्यभोगं नित्यलाभं विस्तारय विस्तारय मम पंचलाभं सधः सिद्धिं च मयि कुरुतां कुरुतां स्वाहा। ॐ ऐं ह्रीं क्लीं श्रीं पंचदेवाय सधः फलप्रदायकाय महाशक्तये लंबोदर त्रिनयन गरुत्मत कमलासन तपन देवाय च सर्वदुःखं दारिद्र्यं च दूरय दूरय नित्यं धनराशिं स्वास्थ्यं सौभाग्यं यशः तेजः शान्तिं च ददतु ददतु गृहे नित्यभोगं नित्यलाभं विस्तारय विस्तारय मम पंचलाभं सधः सिद्धिं च मयि कुरुतां कुरुतां स्वाहा। ॐ ऐं ह्रीं क्लीं श्रीं पंचदेवाय सधः फलप्रदायकाय महाशक्तये लंबोदर त्रिनयन गरुत्मत कमलासन तपन देवाय च सर्वदुःखं दारिद्र्यं च दूरय दूरय नित्यं धनराशिं स्वास्थ्यं सौभाग्यं यशः तेजः शान्तिं च ददतु ददतु गृहे नित्यभोगं नित्यलाभं विस्तारय विस्तारय मम पंचलाभं सधः सिद्धिं च मयि कुरुतां कुरुतां स्वाहा। ॐ ऐं ह्रीं क्लीं श्रीं पंचदेवाय सधः फलप्रदायकाय महाशक्तये लंबोदर त्रिनयन गरुत्मत कमलासन तपन देवाय च सर्वदुःखं दारिद्र्यं च दूरय दूरय नित्यं धनराशिं स्वास्थ्यं सौभाग्यं यशः तेजः शान्तिं च ददतु ददतु गृहे नित्यभोगं नित्यलाभं विस्तारय विस्तारय मम पंचलाभं सधः सिद्धिं च मयि कुरुतां कुरुतां स्वाहा। ॐ ऐं ह्रीं क्लीं श्रीं पंचदेवाय सधः फलप्रदायकाय महाशक्तये लंबोदर त्रिनयन गरुत्मत कमलासन तपन देवाय च सर्वदुःखं दारिद्र्यं च दूरय दूरय नित्यं धनराशिं स्वास्थ्यं सौभाग्यं यशः तेजः शान्तिं च ददतु ददतु गृहे नित्यभोगं नित्यलाभं विस्तारय विस्तारय मम पंचलाभं सधः सिद्धिं च मयि कुरुतां कुरुतां स्वाहा। ॐ ऐं ह्रीं क्लीं श्रीं पंचदेवाय सधः फलप्रदायकाय महाशक्तये लंबोदर त्रिनयन गरुत्मत कमलासन तपन देवाय च सर्वदुःखं दारिद्र्यं च दूरय दूरय नित्यं धनराशिं स्वास्थ्यं सौभाग्यं यशः तेजः शान्तिं च ददतु ददतु गृहे नित्यभोगं नित्यलाभं विस्तारय विस्तारय मम पंचलाभं सधः सिद्धिं च मयि कुरुतां कुरुतां स्वाहा। ॐ ऐं ह्रीं क्लीं श्रीं पंचदेवाय सधः फलप्रदायकाय महाशक्तये लंबोदर त्रिनयन गरुत्मत कमलासन तपन देवाय च सर्वदुःखं दारिद्र्यं च दूरय दूरय नित्यं धनराशिं स्वास्थ्यं सौभाग्यं यशः तेजः शान्तिं च ददतु ददतु गृहे नित्यभोगं नित्यलाभं विस्तारय विस्तारय मम पंचलाभं सधः सिद्धिं च मयि कुरुतां कुरुतां स्वाहा। ॐ ऐं ह्रीं क्लीं श्रीं पंचदेवाय सधः फलप्रदायकाय महाशक्तये लंबोदर त्रिनयन गरुत्मत कमलासन तपन देवाय च सर्वदुःखं दारिद्र्यं च दूरय दूरय नित्यं धनराशिं स्वास्थ्यं सौभाग्यं यशः तेजः शान्तिं च ददतु ददतु गृहे नित्यभोगं नित्यलाभं विस्तारय विस्तारय मम पंचलाभं सधः सिद्धिं च मयि कुरुतां कुरुतां स्वाहा। ॐ ऐं
ह्रीं क्लीं श्रीं पंचदेवाय सदः फलप्रदायकाय महाशक्तये लंबोदर त्रिनयन गरुत्मत कमलासन तपन देवाय च सर्वदुःखं दारिद्र्यं च दूरय दूरय नित्यं धनराशिं स्वास्थ्यं सौभाग्यं यशः तेजः शान्तिं च ददतु ददतु गृहे नित्यभोगं नित्यलाभं विस्तारय विस्तारय मम पंचलाभं सदः सिद्धिं च मयि कुरुतां कुरुतां स्वाहा। ॐ ऐं ह्रीं क्लीं श्रीं पंचदेवाय सदः फलप्रदायकाय महाशक्तये लंबोदर त्रिनयन गरुत्मत कमलासन तपन देवाय च सर्वदुःखं दारिद्र्यं च दूरय दूरय नित्यं धनराशिं स्वास्थ्यं सौभाग्यं यशः तेजः शान्तिं च ददतु ददतु गृहे नित्यभोगं नित्यलाभं विस्तारय विस्तारय मम पंचलाभं सदः सिद्धिं च मयि कुरुतां कुरुतां स्वाहा। ॐ ऐं ह्रीं क्लीं श्रीं पंचदेवाय सदः फलप्रदायकाय महाशक्तये लंबोदर त्रिनयन गरुत्मत कमलासन तपन देवाय च सर्वदुःखं दारिद्र्यं च दूरय दूरय नित्यं धनराशिं स्वास्थ्यं सौभाग्यं यशः तेजः शान्तिं च ददतु ददतु गृहे नित्यभोगं नित्यलाभं विस्तारय विस्तारय मम पंचलाभं सदः सिद्धिं च मयि कुरुतां कुरुतां स्वाहा। ॐ ऐं ह्रीं क्लीं श्रीं पंचदेवाय सदः फलप्रदायकाय महाशक्तये लंबोदर त्रिनयन गरुत्मत कमलासन तपन देवाय च सर्वदुःखं दारिद्र्यं च दूरय दूरय नित्यं धनराशिं स्वास्थ्यं सौभाग्यं यशः तेजः शान्तिं च ददतु ददतु गृहे नित्यभोगं नित्यलाभं विस्तारय विस्तारय मम पंचलाभं सदः सिद्धिं च मयि कुरुतां कुरुतां स्वाहा। ॐ ऐं ह्रीं क्लीं श्रीं पंचदेवाय सदः फलप्रदायकाय महाशक्तये लंबोदर त्रिनयन गरुत्मत कमलासन तपन देवाय च सर्वदुःखं दारिद्र्यं च दूरय दूरय नित्यं धनराशिं स्वास्थ्यं सौभाग्यं यशः तेजः शान्तिं च ददतु ददतु गृहे नित्यभोगं नित्यलाभं विस्तारय विस्तारय मम पंचलाभं सदः सिद्धिं च मयि कुरुतां कुरुतां स्वाहा। ॐ ऐं ह्रीं क्लीं श्रीं पंचदेवाय सदः फलप्रदायकाय महाशक्तये लंबोदर त्रिनयन गरुत्मत कमलासन तपन देवाय च सर्वदुःखं दारिद्र्यं च दूरय दूरय नित्यं धनराशिं स्वास्थ्यं सौभाग्यं यशः तेजः शान्तिं च ददतु ददतु गृहे नित्यभोगं नित्यलाभं विस्तारय विस्तारय मम पंचलाभं सदः सिद्धिं च मयि कुरुतां कुरुतां स्वाहा। ॐ ऐं ह्रीं क्लीं श्रीं पंचदेवाय सदः फलप्रदायकाय महाशक्तये लंबोदर त्रिनयन गरुत्मत कमलासन तपन देवाय च सर्वदुःखं दारिद्र्यं च दूरय दूरय नित्यं धनराशिं स्वास्थ्यं सौभाग्यं यशः तेजः शान्तिं च ददतु ददतु गृहे नित्यभोगं नित्यलाभं विस्तारय विस्तारय मम पंचलाभं सदः सिद्धिं च मयि कुरुतां कुरुतां स्वाहा। ॐ ऐं ह्रीं क्लीं श्रीं पंचदेवाय सदः फलप्रदायकाय महाशक्तये लंबोदर त्रिनयन गरुत्मत कमलासन तपन देवाय च सर्वदुःखं दारिद्र्यं च दूरय दूरय नित्यं धनराशिं स्वास्थ्यं सौभाग्यं यशः तेजः शान्तिं च ददतु ददतु गृहे नित्यभोगं नित्यलाभं विस्तारय विस्तारय मम पंचलाभं सदः सिद्धिं च मयि कुरुतां कुरुतां स्वाहा।
ॐ ऐं ह्रीं क्लीं श्रीं पञ्चदेवाय सधः फलप्रदायकाय महाशक्तये लम्बोदर त्रिनयन गरुत्मत कमलासन तपन देवाय च सर्वदुःखं दारिद्र्यं च दूरय दूरय नित्यं धनराशिं स्वास्थ्यं सौभाग्यं यशः तेजः शान्तिं च ददतु गृहे नित्यभोगं नित्यलाभं विस्तारय विस्तारय मम पंचलाभं सधः सिद्धिं च मयि कुरुताम स्वाहा। मंत्र को लाइक शेयर करें और अगर आप इस दरबार में पहली बार पधारे हैं तो चैनल को सब्सक्राइब करके इस दरबार की घंटी को जरूर बजाएं भक्तों। अब आप पांचों देवताओं का स्मरण करके इस मंत्र उच्चारण पाठ को एकाग्रता और पूरे विश्वास से पूरा सुने। पंचदेवों की दिव्य कृपा से आपकी गरीबी और पापों का नाश होकर आपके जीवन में अपार धन दौलत पैसा और 5 लाभ तुरंत आना शुरू हो जाएगा। सिर्फ आप सच्चे मन और पूरी श्रद्धा से पूरा श्रवण करें। अगर यह मंत्र आपको प्रभावी लगा हो तो इस मंत्र पाठ को रोज सुने। पांचों देवताओं पर आस्था रखें। आपका जीवन सफलता से हमेशा परिपूर्ण रहेगा भक्तों।